नमो भगवते वासुदेवाय। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभि अर्थान् कामानजस्रं वितरसि परमानन्द सान्द्रं गतिं च इत्थं निशेषलभ्यो निरवधिकफल पारिजातो हरे त्वं शूद्रं तं चक्रवाडी द्रुममभिलषति व्यक्तम् अर्तिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्ध्वतिलगत् प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमात्रकसितोल्लासं सुनासापुरम् गण्डोद्यन्मकरापकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्गारि पङ्गेरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्चिच्छिदम् पठन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिचप्ते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिघ्राणे घ्राणं श्रवणमभिते चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 24 प्रह्लादचरितम् हिरण्याक्षे प्रोतिप्रवर वपुषा देव भवदा हदेशोगक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भ कशिपुरमराराधिसदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु तपस्विता न चरचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाध्यैरनिनरम् वरं लब्ध्वा तृप्तो जगदिह भवन्नायकमिदं परीक्षुन्नन्निद्राद् अहरद दिवं त्वामगणयन् निगन्तुं त्वां भूयत्तव पदमवाप्सस्य च रिपोः बहिर्दृष्टेरन्तर्हितहृदये सूक्ष्मवपुषां नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भियायादं मत्वा स खलु जिदकाशीनिववृते तस्योऽस्य प्रह्लाद समजनि सुतो गर्भवसतौ मुनेर्वीणापाणे अधिगत भवद्भक्तिमहिमां स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यं तव चरणदास्यं निजसूते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुं गुरुप्रोक्तं चासौ इदं भद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किम् इति परिपृष्टेदतनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतीर्थ्येते विविदन् वदोपायानस्मिन् व्यतनुद भवत्पादशरणे सशूलैराविद्धसुबहुमधितो दिग्गजगणैः महासर्पैर्दष्टोऽपि अनशनगराहारविधुदः गिरीन्द्रावक्षिप्तोऽप्यकक परमात्मन् अयि विभो त्वयि न्यस्तात्मत्वात् किम् अभिननिपीडात्मवचदः ततः शङ्काविष्टः स पुनरधिदुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुण पश्यैस्तमरुणत्
गुरोश्चासान्निध्ये स पुनरगुणान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परमम् अभिविज्ञानम् अशिषत् पिता शृण्वन् भारप्रगरमखिलम् त्वत्स्तुतिपरम् रुषान्दप्राहैनम् कुलहतग कस्मै बलम् इति बलं मे वैकुण्ठस्तव च जगतां चाभिसबलम् स एव त्रैलोक्यं सकलमिति धीरोऽयम् अगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्दे स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द ॐ नमो भगवते वासुदेवाय